अस्तु तर्हि अत्र किं भवति आरूढलग्नम् आरूढलग्नात् सप्तमे शुभग्रहः चेत् शुभशकुनं पृच्छकः अथवा दृष्टः इति अस्माभिः वक्तव्यं। यदा पृच्छकः आगच्छति किम् इति चिन्तनीयं, सः आगच्छति उपविशति अस्तु सः आगत्य किमपि वदति मम एकस्मिन् विषये अस्तु इदानीम् अस्माभिः किं वक्तव्यं, सः यस्मिन् दिशि आगतवान् अवन् एतद् दिक्किवदन् सः यस्मिन् दिशि आगतवान् तद् दिक् ज्ञात्वा आरूढलग्नं चिन्तनीयम्। इदानीं कन्याम् आरूढलग्नं चिन्तयति चेत् किमस्ति, सप्तमभावे शनिः भवति। कन्या आरूढलग्न सप्तमे शनि तथा अस्ति चेत् किं वक्तव्यं, पापग्रहः। तर्हि आरूढलग्नात् पापग्रहः सप्तमे चेत् किमस्ति, अशुभशकुनं शुभशकुनं नास्ति। इदानीम् अहम् उदाहरणार्थं किं स्वीकरोमि, धनुर्लग्नं स्वीकरोमि। तर्हि सप्तमे किम् अभवत्, गुरुशुक्रः शुभग्रहौ। अतः यदि शुभग्रहौ सप्तमे स्तः तर्हि किं वक्तव्यं, शुभशकुनं। सप्तमे यः ग्रहः अस्ति तद् दृष्ट्वा शुभः अस्ति शुभशकुनम्, अशुभः अस्ति अशुभशकुनं। सरलं, बहु सरलम्। अग्रे किं वदति, आरूढलग्नात् केन्द्रेषु पापाः सन्ति। आरूढलग्नम् अस्ति तत्र कन्या वा धनुः वा अस्ति, तत्र सप्तमे पापः, दशमे तत्र किं वदति, कर्म आरूढ सुख नाम लग्न सप्तम चतुर्थ नाम साधारणतया केन्द्रभागेषु किं भवति, अत्र पापग्रहाः स्थिते अशुभशकुनः। पुनः आरूढलग्नात् केन्द्रेषु शुभग्रहाः स्थिते शुभशकुनः एतत् 100 श्लोक नंबर 10 पश्यतु, 100तमः